अस्मद्गुरुभ्यो नमः। श्रीरामस्तोत्रशतनामस्तोत्रं श्रीरामो रामभद्रस्य रामचन्द्रस्य शाश्वितः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जयित्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो धान्तः शरणत्राणतत्परः वालिप्रमथनो वाग्मी सत्यवाक्सत्यविक्रमः सत्यव्रतो व्रतधरः सदानमदाश्रितः कौसलेयकरध्वंसी विराधवपण्डितः आधववदभीषणपरित्राण हरिकोदण्डकण्डनः सप्तसालप्रभेत्या च ससुग्रीवो शिरो हरिहरः जामदग्नमहादर्प दलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगसभेषजम् भूषणत्रिशिरोऽहंतो त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमश्रीलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः वर्तन अहल्या शापशवनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जगन्मित्रो जगद्गुरुः वृक्षवानरसङ्गाती चित्रकूटसमाश्रयः जयन्त्रत्राणवरदा सुमित्रा पुत्रो सेवितः सर्वदेवादिदेवस्य मृतवानरजीवनः मायामारीचान्ता च महादेवो महामुषः महायोगी सर्वदेवस्वाम्यो ब्रह्मयो मुनिसंस्तुतः महायोगी महाधारः सुग्रीवेशराज्यदः सर्वपुण्यादिकफलः सर्वस्फुटः सर्वकरः सर्वाघनाशनम् आदिपुरुषो परमपुरुषो महापुरुष एव च पुण्योदयो दयासारः पुराणपुरुषोत्तमः स्मितभक्तो मितभाषे पूर्वभाषे च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानसचारित्रो महादेवादिपूजितः शीतकुज्जितवारासे सर्वतीर्थमयो हरिः श्यामाङ्गसुन्दरसूरः पीतावासाधरन्धरः सर्वयज्ञाधिपो यज्वाजरामरणवर्जितः परमात्मा परब्रह्म सच्चिदानन्दविग्रहः परं ज्योति परं धाम पराकाश परात्परः पारे परे स पारापारः सर्वदेवात्मकः परः इति रामाष्टोत्तरशतनाम स्तोत्रम्।